संस्कृतवाङ्मयं द्विविधं विभज्यते वैदिकं लौकिकं। वेदशब्दस्योत्पत्तिः कथं? चत्वारः धातवः वर्तन्ते विदज्ञाने विदसत्तायां विदलरिलाभे विदविचारणे। एतेभ्यः धातुभ्यः घञ् प्रत्ययेन वेदशब्दस्योत्पत्तिः भवति। यदि परीक्षायाम् अयं प्रश्नः आगच्छेत् वेदशब्दे कः प्रत्ययः, तर्हि शुद्धम् उत्तरं भवेत् घञ् प्रत्ययः। वेदशब्दस्य अर्थं प्रतिपादयन् स्वामी दयानन्दः निरुक्तिं करोति ऋग्वेदादिभाष्यभूमिकायां। विदन्ति अर्थात् जानन्ति। प्रथमात् विदधातोः विदन्ति जानन्ति, विद्यन्ते अर्थात् भवन्ति, विन्दन्ते अर्थात् लभन्ते, विन्दन्ति अर्थात् विचारयन्ति। सर्वे मनुष्याः सत्यविद्यां यैः येषु वा तथा विद्वांसश्च भवन्ति ते वेदाः। एकैकशः एकैकेन पदेन सह अन्वयं कुर्मः। सर्वे मनुष्याः सत्यविद्यां यैः ग्रन्थैः विदन्ति अर्थात् जानन्ति ते वेदाः। सर्वे मनुष्याः सत्यविद्यां येषु सत्यविद्याः येषु विद्यन्ते ते वेदाः। सर्वे मनुष्याः यैः वेदैः सत्यविद्यां विन्दन्ते लभन्ते ते वेदाः। सर्वे मनुष्याः येषु वेदेषु सत्यविद्यां विन्दन्ति विचारयन्ति ते वेदाः इति स्वामी दयानन्दः। मनुः वेदविषये वदति सर्वज्ञानमयो हि सः। सः अर्थात् वेदः सर्वज्ञानमयः वर्तते, सर्वमपि ज्ञानं वेदे वर्तते। वेदस्य अपरः अपि विग्रहः वर्तते मन्त्रब्राह्मणयोर्वेदनामध्येयम्। वेदे मन्त्राणां तथा ब्राह्मणानां सम्मेलनं भवति। मन्त्रब्राह्मणयोर्वेदनामध्येयम्। वैदिकं वाङ्मयम् एवं विभक्तुं शक्यमस्ति संहिता ब्राह्मणम्। यतोहि पूर्ववचनानुसारं संहिता ब्राह्मणयोर्वेदनामध्येयम् इति। मन्त्रब्राह्मणयोर् मन्त्रस्य एव अर्थः संहिता वर्तते। अतः वैदिकवाङ्मयं द्विविधमस्ति संहिता ब्राह्मणम्। मन्त्राणां समूहः संहिता इति उच्यते। ब्राह्मणभागस्तु त्रिप्रकारकं भवति। ब्राह्मणम्, आरण्यकम्, उपनिषदः इति। ब्राह्मणरूपभागो संहिताभागस्य व्याख्यारूपः एव, अर्थात् मन्त्राणां व्याख्या एव ब्राह्मणम्, आरण्यकम्, उपनिषदः इत्यत्र भवति। वेदः स्वरूपभेदात् त्रिविधः वर्तते। ऋग्वेदः, यजुर्वेदः, सामवेदश्च। स्वरूपभेदात् मन्त्राणां यत् स्वरूपं भवति तद्दृष्टिकोणेन त्रिविधः वेदत्रयी अपि उच्यते। ऋग्वेदः, यजुर्वेदः, सामवेदश्चेति। रिच्यते अर्थात् स्तूयते। रिच्यते अस्य पदस्य अर्थः स्तूयते। यया सा ऋक् इति। ऋचा इत्यस्य निरुक्तिः यदि पृच्छ्यते चेत् रिच्यते स्तूयते यया सा ऋक् इत्यर्थः वक्तव्यः। यत्र अर्थवशेन पादव्यवस्था अस्ति तेषां छन्दोबद्धानां मन्त्राणां नाम ऋक् इति वेद्यम्। ऋक् अस्य कः अर्थः? यत्र अर्थवशेन पादव्यवस्था अस्ति तेषां छन्दोबद्धानां मन्त्राणां नाम ऋक् इति वर्तते। ऋचां समूहः एव ऋग्वेदः। यजुः पदस्य कः अर्थः? यजुः इत्येतत् पदं यज् धातोः उसि प्रत्यये कृते निष्पद्यते। उसि प्रत्ययः यजुः इत्यत्र उसि प्रत्ययः। यजुंषि गद्यानि भवन्ति। यजुः इत्यस्य अर्थः गद्यं। यजुंषि गद्यानि। यस्मिन् वेदे यज्ञयागादिक्रियाकलापानुरोधेन मन्त्राणां सन्निवेशोऽस्ति स भागः यजुर्वेदः निगद्यते। गद्यस्य प्रप्रथमं दर्शनमपि यजुर्वेदे एव भवति। गद्यकाव्यस्य प्रथमं दर्शनमपि यजुर्वेदे एव भवति। सामवेदः साम इत्यस्य कः अर्थः?
साम इति नपुंसकलिङ्गे पदम् एतद् वर्तते। सा च अमः च इति साम। सा अस्य अर्थः ऋक्, अमः स्वरः। यदा ऋचां सस्वरं गानं भवति तदानीं साम इति पदस्य निष्पत्तिः भवति। सा ऋक् अमः स्वरः, सा च अम च इति साम। यत्र गीतिरूपाः मन्त्राः विद्यन्ते सः उपासनाकाण्डपरो वेदः सामवेदः इति गीयते। वेदव्यासेन मन्त्रसंहितानां सङ्कलनं चतुर्विधतया कृतं। तस्मात् संहिताः चतस्रः सन्ति। अथर्ववेदस्य वेदेषु कदाचित् वेदव्यासात् पूर्वं गणना न भवति स्म, अतः वेदः त्रिविधः भवति स्म: ऋग्वेदः, यजुर्वेदः, सामवेदः। वेदव्यासेन चतुर्विधतया संहितानां विभाजनं कृतमस्ति, अत एव वेदाः चत्वारः स्मृताः, भवन्तः जानन्ति एव। चतुर्थः वेदः कः? अथर्ववेदः। अथर्वशब्दस्य कः अर्थः? थर्वधातुः कौटिल्य कुटिलतार्थकः भवति, तथा हिंसावाचकः अपि भवति। थर्वधातु थर्व, न थर्व इति अथर्व। कौटिल्यस्य अभावः, कुटिलतायाः अभावः अथर्व, अत एव अथर्वशब्दस्य अर्थः भवति अकुटिलतावृत्त्या अहिंसावृत्त्या च मनसः स्थैर्यप्राप्तकर्ता जनः अथर्वा। अथर्वा नामकः एकः ऋषिः अपि बभूव। सः अकुटिलः आसीत्, कुटिलः नासीत्, तथा अहिंसकः आसीत्, हिंसारहितः आसीत्, मनसः स्थिर मनः आसीत् सः जनः। अस्याः व्युत्पत्त्याः सम्पुष्टौ अथर्ववेदे योगस्य प्रतिपादकाः अनेके प्रसङ्गाः अस्मिन् वेदे प्राप्यन्ते। कस्मिन् वेदे? अथर्ववेदे। अथर्वा नामकेन ऋषिणा एते मन्त्राः दृष्टाः, अत अपि एतस्य वेदस्य नाम अथर्ववेदः इति उच्यते। अथर्ववेदस्य एकं विशिष्टं महत्त्वम् एतदपि अस्ति। अन्ये सर्वेपि वेदाः पारलौकिकं फलं प्रयच्छन्ति, परन्तु अथर्ववेदः इहलौकिकमपि फलं ददाति, ऐहिकमपि फलं ददाति। जीवनं सुखसमन्वितं कर्तुं येषामपि साधनानाम् अपेक्षा भवति, तेषां सिद्ध्यर्थम् अस्मिन् वेदे विविधानाम् अनुष्ठानानां विधानं विहितमस्ति। मारणं, मोहनम्, उच्चाटनम् इत्यादि, तथा ऐश्वर्यैः यज्ञैः भौतिकसुखसुविधाः प्राप्यन्ते, तेषां मन्त्राणां सङ्कलनम् अस्मिन् वेदे विद्यते। आयुर्वेदस्य, पुनः भैषज्यशास्त्रस्य, पुनः शल्यक्रियादीनाम् अथवा आधुनिकविज्ञानं यदुच्यते तस्य प्रप्रथमं दर्शनम् अथर्ववेदे भवति इति वक्तुं शक्नुमः। ब्राह्मणं नाम किं? यतोहि संहिताब्राह्मणयोर्नाम वेदः आसीत्। ब्राह्मणं ब्रीहि वृद्धौ इति धातोः निष्पन्नं पदं भवति ब्राह्मणं। ब्रह्म पदस्य कः अर्थः? वेदः। वेदस्य एव पर्यायवाची पदम् अस्ति ब्रह्म। ब्रह्म अर्थात् वेदः। व्याकरणे अपि शब्दब्रह्म यद्वर्तते, अतः वेदे अपि शब्दतत्त्वं वर्तते, अतः ब्रह्मवेदयोर्मध्ये कश्चनपि भेदः न वर्तते, अतः ब्रह्म नाम वेदः। तस्य व्याख्या ब्राह्मणं, ब्रह्मणः व्याख्या ब्राह्मणम् इति केचित् जनाः प्रतिपादयन्ति। सामान्येन यज्ञस्य स्वरूपप्रतिपादको ब्राह्मणभागः भवति। ब्राह्मणभागे यज्ञानां स्वरूपप्रतिपादनं भवति, तस्मिन् यज्ञे किं कर्तव्यं भवति इत्यादिकम्। आरण्यकं, ब्राह्मणस्य एकः भिन्नः प्रकारः आरण्यकम् अस्ति। ब्राह्मणम् आरण्यकम् उपनिषद् इति ब्राह्मणस्य एव त्रयः भेदाः पूर्वम् अस्माभिः उक्ताः। अरण्ये पठ्यमिति आरण्यकम्, अरण्ये अर्थात् वने। यज्ञस्य आध्यात्मिकं रूपं ये वेदभागाः विवेचयन्ति तानि आरण्यकानि भवन्ति। यज्ञस्य आध्यात्मिकं किं रूपम् अस्ति, एतदर्थम् आरण्यकग्रन्थाः उपकारं कुर्वन्ति। एकं कथनं वचनमपि प्रसिद्धमस्ति, आरण्यकं च वेदेभ्यः औषधिभ्यो मृतं यथा। यथा औषधिभ्यः मृतस्य चयनं क्रियते, तथैव वेदेभ्यः आरण्यकचयनं भवति, मुख्यांशचयनं भवति इति। उपनिषदः ब्रह्मबोधिकाः मोक्षसाधनानि। अयमेव भागः वेदस्य अन्तरूपतया वेदान्त इति उच्यते। ब्रह्मणः साक्षात्कारे
अर्थात मोक्षस्य साधनाया साधनभूताः एते ग्रन्थाः उपनिषद् नाम्ना प्रथिताः वर्तन्ते। अस्य पदस्य उत्पत्तिः कथं भवति? उप तथा नि उपसर्गपूर्वक विशरण गति अवसादन त्रि अर्थकः एषः षद्लरी धातुः वर्तते। षद्लरी धातोः त्रयः अर्थाः भवन्ति: विशरणार्थः, गत्यर्थः, अवसादनार्थः। अस्मात् षद्लरी धातोः उपनिपूर्वक षद्लरी धातोः क्विप प्रत्ययकृते एतत् उपनिषत् पदं निष्पन्नं भवति। उपनिषदि उपनिषदति अर्थात विनाशयति। उपनिषदति अर्थात विनाशयति। कम? अनर्थकरं संसारं। संपूर्ण संसारः अनर्थकरः वर्तते। संसार जगत् मिथ्या, ब्रह्म सत्यं जगन् मिथ्या। अतः संसारम् अनर्थकरं संसारं विनाशयति। उपनिषदति अर्थात विनाशयति। संसार कारणभूताम् अविद्यां च शिथिलयति। अविद्यां शिथिलयति। कीदृशीम् अविद्यां? या संसारस्य कारणभूता वर्तते अविद्या, तां शिथिलयति। ब्रह्म च गमयति। गत्यर्थे गमयति, प्रापयति ब्रह्म। कं प्रापयति? ब्रह्म। ब्रह्मणः साक्षात्कारं कारयति इति उपनिषत्। उपनिषत् शब्दस्य रहस्यमपि अर्थः भवति। अध्यात्मविद्यायाः रहस्यं ये ग्रन्थाः प्रतिपादयन्ति तेऽपि उपनिषदः कथ्यन्ते। प्रमुखाः उपनिषदः इत्थं 10 वर्तन्ते। ईशकेन कठप्रश्न मुण्डमाण्डुक्यतित्तिरिः ऐतरेयं च छान्दोग्यं बृहदारण्यकं 10। इत्थं 10 उपनिषदः प्रमुखाः सन्ति। मन्त्रपदस्य कः अर्थः? मननात् मन्त्रः। मन धातोः ष्ट्रन् प्रत्ययेन, केन प्रत्ययेन? ष्ट्रन्। मन धातोः ष्ट्रन् प्रत्ययेन मन्त्रपदस्य उत्पत्तिः भवति। मन धातुस्तु ज्ञानार्थे वर्तते, विचारार्थे वर्तते तथा सत्कारार्थे वर्तते। दिवादिगणे मन धातोः अर्थः ज्ञानार्थः वर्तते। तनादिगणे उभयमपि अर्थः वर्तते, विचारार्थः तथा सत्कारार्थः। अतः मन्त्रः त्रिविधः भवति: ज्ञानार्थकः मन्त्रः, विचारार्थकः मन्त्रः, सत्कारार्थकः मन्त्रः। प्रतिवेदं ब्राह्मणानि कानि भवन्तः जानन्ति एव। संभावलोकनं कुर्मः। ऋग्वेदस्य ऐतरेय ब्राह्मणं, कौशितकी ब्राह्मणं चेति ब्राह्मणद्वयं वर्तते। एतयोः ऐतरेय ब्राह्मणम् अधिकं प्रसिद्धमस्ति। ऐतरेय ब्राह्मणे 8 पञ्चिकाः वर्तन्ते। 8 पञ्चिकाः, कश्चन भागः वर्तते। पञ्चिका नाम कश्चन एकः भागः। कति भागाः वर्तन्ते? 8 भागाः। एकस्यां पञ्चिकायां कति अध्यायाः? 5 अध्यायाः। अतः एव तस्य नाम पञ्चिका इति। अतः 8 पञ्चिकाः, प्रतिपञ्चिकं 5 अध्यायाः, आहत्य 40 अध्यायाः। 8 गुणे 5 40 अध्यायाः कुत्र सन्ति? ऐतरेय ब्राह्मणे सन्ति। कौशितकी ब्राह्मणे तु केवलं 30 अध्यायाः, 30 अध्यायाः वर्तन्ते। ऋग्वेदस्य द्वे एव ब्राह्मणे स्तः। सामवेदस्य बहवः ब्राह्मणभागाः सन्ति, परन्तु ताण्ड्यमहाब्राह्मणम् इति प्रसिद्धमस्ति। अयं ग्रन्थः 25 अध्यायशाली वर्तते। एवं च 25 महाब्राह्मणमपि एतस्य एव ताण्ड्यब्राह्मणस्य संज्ञा वर्तते। ताण्ड्यब्राह्मणम् अर्थात् 25 ब्राह्मणमपि एतस्य एव नाम अस्ति, अपरं नाम अस्ति, पर्यायवाचि पदमस्ति। यजुर्वेदस्तु द्विविधः: कृष्णयजुर्वेदः, शुक्लयजुर्वेदः। कृष्णयजुर्वेदः किमर्थम् एतत् नाम वर्तते? यतोहि गद्यपद्यमिश्रितः यः वेदः तत् मिश्रितवेदकारणात् कृष्णयजुर्वेदः इति भवति। तत्र गद्यमपि अस्ति, पद्यमपि अस्ति। कृष्णयजुर्वेदस्य प्रसिद्धं ब्राह्मणं वर्तते तैत्तिरीयब्राह्मणं। तैत्तिरीय उपनिषदपि तैत्तिरीय ब्राह्मणमपि कृष्णयजुर्वेदस्य वर्तते। शुक्लयजुर्वेदस्य शतपथब्राह्मणम् एतदपि महत् प्रसिद्धं वर्तते। अत्र 100 अध्यायाः वर्तन्ते। शतपथ इति 100 अध्यायाः। अथर्ववेदस्य गोपथब्राह्मणम् एतद् ब्राह्मणं सर्वब्राह्मणेषु
अर्वाचीनं वर्तते, नवीनं ब्राह्मणं वर्तते। अत्र खण्डद्वयमेव वर्तते। प्रथमखण्डे 5 द्वितीयखण्डे 6 आहत्य 11 अध्यायाः कुत्र वर्तन्ते? गोपथब्राह्मणे। गोपथब्राह्मणम् अन्तिमवेदस्य अथर्ववेदस्य वर्तते गोपथब्राह्मणम्। प्रतिवेदम् आरण्यकानि। ऋग्वेदस्य आरण्यकद्वयं वर्तते, ऐतरेयारण्यकं, साङ्ख्यायन आरण्यकं च। कृष्णयजुर्वेदस्य तैत्तिरीयम् आरण्यकं, सामवेदस्य जैमिनीयशाखायाः जैमिनीयोपनिषद् ब्राह्मणमेव तवलकार आरण्यकम् इति नाम्ना प्रसिद्धम् अस्ति। तवलकार आरण्यकमेव तवलकार ब्राह्मणमपि जैमिनीयोपनिषद् ब्राह्मणमपि एतस्य एव अपरं नाम वर्तते, समानमस्ति। प्रतिवेदम् उपनिषदः। ऋग्वेदस्य उपनिषद्द्वयमस्ति, ऐतरेय उपनिषत्, कौशितकी उपनिषत्। यजुर्वेदः द्विविधः, शुक्ल कृष्ण। ईशावास्योपनिषत् बृहदारण्यकोपनिषत् शुक्ल यजुर्वेदस्य, कृष्ण यजुर्वेदस्य तैत्तिरीय महानारायण कठ श्वेताश्वतर मैत्रायणी एताः उपनिषदः वर्तन्ते। सामवेदस्य छान्दोग्य उपनिषद केनोपनिषद। अथर्ववेदस्य मुंडकोपनिषद, मांडुक्योपनिषद, प्रश्नोपनिषद एवं तिस्रः उपनिषदः वर्तन्ते। मुंड मांडुक्य प्रश्न अथर्ववेदस्य, छान्दोग्य केनोपनिषद सामवेदस्य, तैत्तिरीय उपनिषद कृष्ण यजुर्वेदस्य प्रसिद्ध उपनिषद वर्तते। ईशावास्योपनिषद बृहदारण्यकोपनिषद शुक्ल यजुर्वेदस्य, ऐतरेय कौशितकी ऋग्वेदस्य अस्ति। प्रतिवेदम् उपवेदाः। 4 उपवेदाः, 4 वेदाः। आयुर्वेदः कस्य? ऋग्वेदस्य उपवेदः आयुर्वेदः वर्तते। धनुर्वेदः यजुर्वेदस्य, गन्धर्ववेदः सामवेदस्य। गायनादिकं गन्धर्वाः कुर्वन्ति स्म, अतः गन्धर्ववेदः। स्थापत्यवेदः अथर्ववेदस्य। अस्माभिः पूर्वमपि उक्तम्, अथर्ववेदे एव नवीन तकनीकी विज्ञानं वर्तते, अतः स्थापत्य विज्ञानम् अथर्ववेदे वर्तते। स्मरणीयांशौ 2 एव वर्तते अत्र, आयुर्वेदः ऋग्वेदस्य, धनुर्वेदः यजुर्वेदस्य। प्रतिवेदं शाखाः। ऋग्वेदस्य शाखाः शाकल, बाष्कल, आश्वलायन, शाङ्कायन, माण्डूक्यायन। अन्याः शाखाः न मिलन्ति, केवलं शाकल शाखा एव ऋग्वेदस्य उपलब्धा वर्तते। ऋग्वेदः। सामवेदस्य भागद्वयं वर्तते, पूर्वार्चिकभागः, उत्तरार्चिकभागः। सामवेदस्य तिस्रः शाखाः, कौथुम, राणायनीय, जैमिनीय शाखाः। यजुर्वेदः अपि द्विविधः, कृष्ण शुक्ल यजुर्वेदः, कृष्ण यजुर्वेदः। शुक्ल यजुर्वेदस्य शाखाद्वयं, माध्यन्दिनी शाखा, काणव शाखा। कृष्ण यजुर्वेदस्य तैत्तिरीय शाखा, मैत्रायणी, काठक, कठकापिष्ठल शाखाः एवं सन्ति। अथर्ववेदस्य तिस्रः शाखाः, पिप्पलाद, मौद, शौनक शाखाः। पतञ्जलिना वेदानां विषये, वेदशाखानां विषये उक्तमस्ति। सर्वदा परीक्षासु एते प्रश्नाः आगच्छन्ति। पतञ्जलिमतेन अथर्ववेदस्य कति शाखाः सन्ति, सामवेदस्य कति शाखाः सन्ति। पतञ्जलिना उक्तमस्ति 100 अध्वर्युशाखाः। अध्वर्यु नाम यजुर्वेदशाखाः, यतोहि यजुर्वेदस्य एव अध्वर्यु ऋत्विक् भवति, अत एव 100 अध्वर्युशाखाः। सहस्रवर्त्मा सामवेदः। सामवेदस्य सहस्रशाखाः। वर्त्म शब्दस्य अर्थः भवति मार्गः, पन्थाः, अतः सहस्रमार्गाः सामवेदस्य। मार्गाः नाम शाखाः। सहस्रवर्त्मा सामवेदः। 21 बाह्वरिच्यं। बाह्वरिच्यं ऋक् इति ऋग्वेदः। 21 प्रकारकः भवति ऋग्वेदः। 9 अथर्वणो वेदः। अथर्ववेदस्य 9 प्रकाराः वर्तन्ते। 9 प्रकाराः इत्थम्। पतञ्जलिमतानुसारं वेदानां ऋत्विजः भवन्ति। ऋग्वेदस्य होता, यजुर्वेदस्य अध्वर्युः, सामवेदस्य उद्गाता, अथर्ववेदस्य ब्रह्मा। होता, अध्वर्यु, उद्गाता, ब्रह्मा एवं क्रमेण वयं स्मरणं कुर्मः। होता अस्य ऋत्विजः किं कार्यं भवति? होता यज्ञकर्मणि आह्वानं करोति। देवानाम् आह्वानं यः करोति सः भवति होता। विधिपूर्वकं यज्ञं सम्पादयति सः कः भवति? अध्वर्युः। अध्वर्युः नाम
अत्र एतत् स्थापनीयम्, अधुना आचमनं करोतु, अधुना अत्र अक्षतान् समर्पयतु, एतत् यत् किमपि वदति यजमानाय सः जनः भवति अध्वर्युः। सर्वदा गानकर्मणि एव संलग्नः भवति उद्गाता, स्वरबद्धान् मन्त्रान् उच्चैर्गायति उद्गाता। ब्रह्मा कः भवति? यः यज्ञस्य निरीक्षकः भवति। कृता अवेक्षण कर्म, कृतं किमस्ति, अकृतं किमस्ति, अवशिष्टं किमस्ति इति अवेक्षण निरीक्षण कर्म यस्य वर्तते सः भवति यज्ञनिरीक्षकः ब्रह्मा। अथर्ववेदः, वेदस्य ब्रह्मा एव सर्वोपरि भवति इति अस्माभिः ध्यातव्यं भवति। यज्ञकर्मणि ब्रह्मणः पदं सर्वोच्चं भवति। वेदानां पाठः द्विविधाः पाठाः भवन्ति। वेदानां प्रकृतिपाठाः, विकृतिपाठाः। प्रकृतिपाठाः त्रयः भवन्ति: संहितापाठः, पदपाठः, क्रमपाठः। संहितापदक्रमपाठाः त्रिविधाः भवन्ति वेदानां प्रकृतिपाठाः। वेदानां विकृतिपाठास्तु अष्टौ भवन्ति: जटामाला शिखा रेखा ध्वजो दण्डो रथो घनः। अष्टौ विकृतयः प्रोक्ताः क्रमपूर्वा महर्षिभिः। अयं श्लोकः स्मरणीयः वर्तते। कदाचित् बहुविकल्पात्मकः प्रश्नः आगच्छति एव। जटा माला शिखा रेखा ध्वजो दण्डो रथो घनः अष्टौ विकृतयः। प्रकृतिपाठास्तु त्रयः भवन्ति। के पाठाः? प्रकृतिपाठाः, संहिता पदक्रमपाठाः। संहितापाठः वेदानां सर्वसामान्यः यः पाठः, सामान्यपाठः संहितापाठः। यथा औषधयः संवदन्ते सोमेन सह राज्ञा। एकस्मिन् वाक्ये सरलतया मन्त्रस्य उच्चारणं। पदपाठः पदच्छेदपूर्वकं यः पाठः क्रियते सः पाठः पदपाठः। यथा प्रत्येकमपि पदं भिन्नरूपेण उच्यते सः पाठः पदपाठनाम्ना उच्यते। औषधयः पूर्णविरामः सं वदन्ते सोमेन सह राज्ञा इति पदपाठः वर्तते। क्रमपाठः यत्र पदपाठगतं प्रतिपदं पूर्वोत्तरपदाभ्यां संगमय्य द्विवारम् उच्चार्यते। पदद्वयम् उच्यते, द्वितीयं पदं अग्रिमपदस्य उच्चारणात् पूर्वं पुनः उच्यते। द्वितीयं पदं वारद्वयम् उच्यते। यथा औषधयः सम इति पदम् अग्रे पुनः उच्यते। सं वदन्ते सोमेन सह राज्ञेति राज्ञा इत्थम्। क्रमपाठाः एते त्रयः प्रकृतिपाठाः, संहिता पदक्रमपाठाः प्रकृतिपाठाः। जटा माला शिखा रेखा एते पाठाः विकृतिपाठाः। अत्र विस्तारभयात् न गच्छामः। जटापाठः कथं भवति इति गच्छामः। आयोगपरीक्षायां तथा आवश्यकं नास्ति। वेदाङ्गानि षड् वेदाङ्गानि भवन्ति: शिक्षा, छन्दः, व्याकरणं, निरुक्तं, कल्पः, ज्योतिषम्। एकः श्लोकः स्मर्तव्यः येन कदापि विस्मरणं न भवति। अत्र अस्मिन् वेदपुरुषस्य यानि अङ्गानि अत्र चिह्नाङ्कनं कृतमस्ति: ज्योतिषं नेत्रमस्ति, निरुक्तं कर्णः निरुक्तमस्ति। एवं छन्दः पादौ तु वेदस्य, हस्तौ कल्पोऽथ पठ्यते। ज्योतिषामयनं चक्षुर्निरुक्तं श्रोत्रमुच्यते। शिक्षाघ्राणं तु वेदस्य, मुखं व्याकरणं स्मृतं। तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते। अयं श्लोकः पाणिनीयशिक्षायां विद्यते। एतेषाम् अङ्गानां विषये अन्येपि श्लोकाः ज्योतिषग्रन्थेषु उपलब्धाः वर्तन्ते। शिक्षा, व्याकरणं, निरुक्तम् एतानि त्रीणि अपि अङ्गानि किञ्चित् सूक्ष्म अन्तरयुक्तानि वर्तन्ते। केषाञ्चन छात्राणां भ्रमः भवति, कदाचित् शिक्षानां व्याकरणशिक्षाया वा अथवा निरुक्तं नाम व्याकरणम् एव, यतोहि प्रकृतिप्रत्ययविभेदः तत्रापि क्रियते। अतः अस्माभिः तथा न चिन्तनीयं। शिक्षा नाम किं? प्रातिशाख्यानि शिक्षाणां पूर्वरूपाणि वर्तन्ते, किन्तु तानि वेदाङ्गसंज्ञाना व्यवह्रियन्ते। शिक्षानां तच्छास्त्रं येन वेदमन्त्राणाम् उच्चारणं शुद्धं सम्पाद्यते। वेदमन्त्राणाम् उच्चारणशिक्षां ये ग्रन्थाः बोधयन्ति ते ग्रन्थाः शिक्षाग्रन्थाः।
स्वर वर्णाद्युच्चारण प्रकारो यत्र शिक्षते उपदिश्यते सा शिक्षा इति। तैत्तिरीयोपनिषदस्य आरम्भे उपनिषदः आरम्भे एतद् उक्तमस्ति। अथ शिक्षां व्याख्यास्यामः। वर्णः स्वरः मात्रा बलं साम संतान इत्युक्तः शिक्षाध्यायः। वर्णः कः? वर्ण अकारादिः, अकारादि वर्णाः भवन्ति। स्वरस्य कः अर्थः अत्र? उदात्तादिः। मात्रायाः अर्थः ह्रस्वादि। बलम् अर्थात् स्थानप्रयत्नौ। साम इति निषादादि स्वराः। सन्तानः विकर्षणादिः। एतदेव अवबोधनं ये ग्रन्थाः कुर्वन्ति कारयन्ति ते ग्रन्थाः शिक्षाग्रन्थाः। शिक्षायाः प्रयोजनमस्ति वर्णः स्वरः मात्रा बलं साम संतान इत्युक्तः शिक्षाध्यायः। प्रमुखाः शिक्षाग्रन्थाः इत्थं सन्ति। एकवारं झटिति उच्चारणं करोमि। कदाचित् पाणिनीयशिक्षा एव श्रुता स्यात् छात्रैः, अतः एव एतदर्थम् एतत् स्लैड् निर्मितमस्ति। व्यासशिक्षा, भरद्वाजशिक्षा, पाणिनीयशिक्षा, याज्ञवल्क्यशिक्षा, वासिष्ठी, कात्यायनी, पाराशरी, माण्डव्य, अमोघा, नन्दिनी, माद्यन्दिनी, वर्णरत्नप्रदीपिका, केशवी, मल्ल, शर्म, स्वराङ्कश, षोडश श्लोकी, अवसान निर्णय, स्वरभक्तिलक्षण, प्रातिशाख्य प्रदीप, नारदीया, गौतमी शिक्षा, लोमेन्शी शिक्षा, माण्डुकी शिक्षा, कामसन्धान शिक्षा, गलभ्रुरु शिक्षा, मनस्वार शिक्षा। इत्थं बहवः शिक्षाग्रन्थाः सन्ति, परन्तु अस्माभिः पाणिनीयशिक्षा, नारदीयशिक्षा, याज्ञवल्क्यशिक्षा इत्येताः एव शिक्षाः श्रुताः पूर्वं वर्तन्ते। कल्पः कल्प्यते अर्थात् समर्थ्यते। यागादिभिः कैः? यागादिभिः तत् कल्पः। कल्पो नाम वेदविहितानां कर्मणाम् आनुपूर्वेण कल्पनाशास्त्रम्। वेदे यानि अपि कर्माणि उक्तानि सन्ति तेषां कर्मणां कः क्रमः अस्ति, पूर्वं किं कर्तव्यं, तदनन्तरं किं कर्तव्यम् इत्यादिकं कल्पनां यत् शास्त्रं करोति तद् भवति कल्पशास्त्रम्। कल्पशास्त्रे मुख्यतः चतुर्विधभेदाः वर्तन्ते। श्रौतसूत्रं, गृह्यसूत्रं, धर्मसूत्रं, सुल्बसूत्रं। श्रौतसूत्रम् इत्युक्ते सामान्येन वदामः चेत् ब्राह्मणग्रन्थेषु वर्णितानां यज्ञानां, महद् यज्ञानां क्रमबद्धं वर्णनं यत्र वर्तते तद्भवति श्रौतसूत्रं। विशिष्टयज्ञानां यत्र वर्णनं वर्तते गृह्यसूत्रं। गृहस्थ आश्रमस्य कृते ये यज्ञाः आवश्यकाः वर्तते, यानि अनुष्ठानानि आवश्यकानि सन्ति, षोडश संस्काराणां वर्णनं कुत्र वर्तते? गृह्यसूत्रे एव वर्तते। गृह्य अग्नि संबद्ध यागानाम् उपनयन विवाह श्राद्धादि संस्काराणां विस्तृतं विवरणं यत्र विद्यते तद्भवति गृह्यसूत्रम्। धर्मसूत्रेषु तु धार्मिकनियमाः, प्रजानां राज्यानां कर्तव्यचर्चा, चतुर्णां वर्णानां दायित्वानि, चतुर्णाम् आश्रमाणां वर्णनं, आश्रमधर्माणां निरूपणं धर्मसूत्रे वर्तते। धर्मसूत्रेभ्यः एव स्मृतिग्रन्थानां जननं प्रजननम् अभवत् इति जनाः वदन्ति। धर्मसूत्रे चतुर्णां वर्णानाम् आश्रमाणां च किञ्च राज्यामपि कर्तव्यानि निर्दिष्टानि सन्ति। शुल्बसूत्रं। शुल्बसूत्रं तु विज्ञानसूत्रं वर्तते, यतोहि वेदिनिर्माणप्रकारं विशेषतः प्रतिपादयति शुल्बसूत्रं। सूत्रस्यास्य वैज्ञानिकं महत्त्वमस्ति। मुख्यतः शुल्बसूत्रं कल्पसूत्रमेव तत् श्रौतसूत्रान्तर्गतम्। श्रौतसूत्रान्तर्गतं यतोहि श्रौतसूत्रे यज्ञानां वर्णनं वर्तते, तत्रैव यज्ञ आरम्भात् पूर्वमेव वेदनिर्माणं क्रियते। शुल्बपदस्य अर्थः वर्तते मापक्रिया, मापनम् एव शुल्बं भवति। इदं सूत्रमेव भारतीय ज्यामितिशास्त्रस्य प्रवर्तकम्। भारते ज्यामितिगणितं यद्वर्तते, रेखागणितं यदुच्यते, तस्य रेखागणितस्य प्रवर्तकम् आरम्भकर्तृसूत्रं शुल्बसूत्रं वर्तते। एवं वक्तुं शक्नुमः। प्रतिवेदं कल्पसूत्राणि। ऋग्वेदस्य कल्पसूत्राणि एवम् आश्वलायन साङ्ख्यायन इति वर्तन्ते। शुक्लयजुर्वेदस्य विस्तारे न गच्छामः। कृष्णवेदस्य बौधायनसूत्रम्, आपस्तम्भसूत्रं, सामवेदस्य लाट्यायन
द्राह्यायण चेति जैमिनी शाखाया स्रोतसूत्रं जैमिनी गोभिल गृहसूत्रमपि प्रसिद्धं वर्तते। अथर्ववेदस्य वैतानसूत्रं कौशिकसूत्रं चेति वैतानसूत्रं तु अर्वाचीनं वर्तते। कौशिकसूत्रे अभिचारक्रिया वर्णनं वर्तते। अभिचारणं नाम तान्त्रिकप्रक्रियाः कौशिकसूत्रे वर्तन्ते। व्याकरणमपि एकं वेदस्य अङ्गं वर्तते। वि आङ्गपूर्वक त्रिधातुः ल्युट् प्रत्ययेन व्याकरणम् इति पदं निष्पन्नं भवति। व्याक्रियन्ते अर्थात् व्युत्पाद्यन्ते अर्थात् विशोध्यन्ते। के विशोध्यन्ते? शब्दाः विशोध्यन्ते। केन? अनेन व्याकरणेन। इत्थं व्युत्पत्तिलभ्यार्थः अस्ति पदमीमांसाकरं शास्त्रं व्याकरणम्। पदस्य मीमांसां करोति, विश्लेषणं करोति, तत् शास्त्रं व्याकरणं भवति। पतञ्जलि मतानुसारं व्याकरणस्य कः अर्थः? लक्ष्यलक्षणे व्याकरणं। लक्ष्यं नाम प्रयोगः। रूपसिद्धिं कुर्मः खलु, तदेव लक्ष्यं नाम प्रयोगः, लक्षणं नाम सूत्रं, नियमः। अतः लक्ष्यलक्षणे सम्मिल्य व्याकरणं भवति पतञ्जलि मतानुसारं। व्याकरणाध्ययनस्य मुख्यप्रयोजनानि एवं 5 मुख्यप्रयोजनानि सन्ति। पुनः 13 गौणप्रयोजनानि सन्ति। रक्षा ऊह आगम लघ्व संदेहाः प्रयोजनं। रक्षोह आगम लघ्व संदेहाः प्रयोजनम् इति पस्पशाह्निके, पतञ्जलिना महाभाष्ये पस्पशाह्निके एतत् सूत्रम् उक्तमस्ति, एतद् वाक्यम् उक्तमस्ति। व्याकरणस्य 3 रूपाणि भवति। छान्दसम् अर्थात् वैदिकं व्याकरणं। वैदिकव्याकरणस्य उदाहरणं प्रातिशाख्यादि ग्रन्थाः वर्तन्ते। लौकिकं व्याकरणं, व्याकरणस्य उदाहरणमस्ति कातन्त्रव्याकरणं, जैनेन्द्रव्याकरणम्। एवं पुनः छान्दसलौकिकं, वैदिक लौकिक उभयविध शब्दानां यत्र विशोधनं कृतं अर्थात् निरुक्ति प्रदर्शन प्रकार प्रकृति प्रत्यय विभाग प्रकार यत्र प्रदर्शितः वर्तते तद्भवति छान्दसलौकिकं। यत्र वैदिक पदानामपि वर्णनं वर्तते, लौकिक पदानामपि व्याकरणं वर्तते, तद्भवति पाणिनीयव्याकरणं वर्तते। पाणिनीयव्याकरणस्य अध्ययनक्रमः द्विविधः वर्तते। सूत्रानुसारी क्रमः, प्रक्रियानुसारी क्रमः। सूत्रानुसारी नाम अष्टाध्याय्यां यत् सूत्रं प्रथमतया पठितमस्ति तत् सूत्रं प्रथमतया एव पठनीयं वर्तते, अधिगन्तव्यं वर्तते, अनन्तरं द्वितीय तृतीय यथाक्रमं। परन्तु प्रक्रियानुसारी क्रमे तु प्रयोग दृष्ट्या सूत्राणाम् एकस्मिन् प्रकरणे बन्धनं भवति। एकस्मिन् प्रयोगे यानि सूत्राणि अपेक्षितानि सन्ति तेषां सूत्राणां प्रयोगपूर्वकं यत् प्रकरणग्रथनं भवति, प्रकरणनिबन्धनं भवति, तद्भवति प्रक्रियानुसारी क्रमः। सिद्धान्तकौमुदी, लघुकौमुदी इत्यत्र प्रक्रियादृष्ट्या एव अत्सन्धि प्रकरणं, संज्ञा प्रकरणम् इत्यादिकं वर्तते। सूत्रानुसारी क्रमे तु एवं प्रकरणविभागः नास्ति। महाभाष्ये यथा काशिकायां निरुक्तं निरुच्यते अर्थात् निःशेषेण उपदिश्यते, तदर्थावबोधनाय पदजातं यत्र तत् निरुक्तमिति। अर्थात् पदस्य अर्थबोधनाय सर्वमपि यत्किमपि उच्यते अर्थात् प्रकृति प्रत्ययः किं विग्रहः व्याख्या टीका टिप्पणी तत्सर्वं निरुक्ते उच्यते। निरुक्तं वस्तुतः निघण्टु निरुक्तयोर्मध्ये कदाचित् भेदं न कुर्वन्ति जनाः, परन्तु निघण्टुः पूर्वं वर्तते, निरुक्तं निघण्टुग्रन्थस्य टीका वर्तते। निघण्टुग्रन्थः पूर्वं वर्तते, निघण्टुग्रन्थस्य टीका वर्तते निरुक्तं, यास्काचार्यस्य निरुक्तम्। इत्थं निरुक्तं केवलं यास्काचार्येण एव न कृतं वर्तते, निघण्टोः टीकाः बहुभिः विद्वद्भिः कृताः वर्तन्ते। एकैकस्य पदस्य संभाविताः अवयवार्थाः यत्र निःशेषेण उच्यन्ते अर्थात् समग्रतया उच्यन्ते तद् निरुक्तं वर्तते। एतद् लक्षणेन निघण्टुनिरुक्तयोर्गणना भवति निरुक्तनाम्ना। निरुक्तकाराः काराणाम् एकवारं नामानि उच्चारयामि। बृहस्पतिः निरुक्तकारः वर्तते, काश्यपः, औपमन्यवः, औदुम्बरायणः, वार्षायणिः, गार्ग्यः, अग्रायणः, शाकपूर्णिः, और्णवाभः, तैटिकी, गालवः, स्थौलाष्ठीवी, रोष्ठुकी, कात्स्थक्यः, कौत्सव्यः, यास्कः। यास्कः महत्वपूर्णः निरुक्तकारः वर्तते।
छन्दः एकम् अङ्गं वर्तते छन्दः छन्दयति अर्थात् प्रीणाति इति छन्दः द्वितीया व्युत्पत्तिः छन्दयति अर्थात् आह्लादयति आनन्दं ददाति इति छन्दः अथवा छन्द्यते अनेन इति छाद्यते अनेन इति छन्दः छन्दांसि छादनात् आवर्णात् इत्येतत् यास्ककथनात् वेदार्थवाचकं छन्दः इत्येतत् पदं छद छादने धातुर्निष्पन्नम् छन्दः इत्यत्र कः धातुः छद धातुः अर्थात् छदि धातुः इकारस्य अनुबन्धत्वात् लोपः छद धातोः छन्दः इति पदस्य व्युत्पत्तिः भवति वेद आवरणकारित्वात् छन्दः अर्थः वेदावरणं करोति इति छन्दः छन्दांसि द्विविधानि भवन्ति वैदिकछन्दांसि लौकिकछन्दांसि वैदिकछन्दांसि इत्युक्ते वेदसम्बन्धीनि छन्दांसि लौकिकछन्दांसि लौकिकसाहित्यसम्बन्धीनि छन्दांसि वैदिकछन्दांसि केवलं वर्णिकानि सन्ति अर्थात् वर्णानां गणना एव क्रियते तत्र मात्राणां गणना न क्रियते वैदिक छन्दसु लौकिकछन्दसु तु वर्णिकानि अपि छन्दांसि भवन्ति मात्रिकानि अपि छन्दांसि वर्णिकानि भवन्तः जानन्ति एव अनुष्टुपादि छन्दांसि मात्रिकानि आर्या आदि छन्दांसि भवन्ति प्रमुख वैदिक छन्दांसि वेदे केषां छन्दसां प्रयोगः कृतः गायत्री उष्णिक् अनुष्टुप् प्रकृतिः बृहति पंक्तिः त्रिष्टुप् जगति अतिजगति शक्वरि अतिशक्वरि कृतिः आकृतिः विकृतिः संस्कृतिः अभिकृतिः उत्कृतिश्च एतेषां छन्दसां प्रयोगः प्रमुखरूपेण कृतः वर्तते इतोपि बहूनि छन्दांसि वर्तते वेदे प्रमुखानि लौकिकानि छन्दांसि अनुष्टुपछन्दः आर्या वियोगिनी पुष्पिताग्रा इंद्रवज्रा उपेन्द्रवज्रा उपजाति दोधकं रतोद्धता मौक्तिकमाला तोटकं भुजंगप्रयातं द्रुतविलंबितं वनशंस्थं स्रग्विणी प्रहर्षिणी वसंततिलका मालिनी पंचचामरं शिखरिणी हरिणी नास्ति हरिणी मंदाक्रांता पृथ्वी शार्दूल विक्रीडितं स्रग्धरा विद्युन्माला स्त्री नारी कन्या तनुमध्या शशिवदना विद्युल्लेखा वसुमती मदलेखा कुमार ललिता चित्रपदा विद्युन्माला मधुमती हसरुतम एवं बहूनि छन्दांसि लौकिकानि छन्दांसि वर्तन्ते एतेषामपि छन्दसां लक्षण उदाहरण स्मरणं यदि कुर्वन्ति भवन्तः चेत् लाभप्रदं भवति पिङ्गलस्यास्ति छन्दः सूत्रं छन्दः सूत्रस्य रचयिता अस्ति पिङ्गलः छन्दशास्त्रे गणसूत्रस्य विशिष्टं महत्त्वं वर्तते गणसूत्रं च वर्तते यमाता राजभानसलगा अत्र अष्टौ गणाः वर्तन्ते के अष्टौ गणाः यगण मगण तगण रगण जगण भगण नगण सगण भवन्तः ह्रस्वदीर्घ लघुगुरु व्यवस्थां जानन्ति एव कथं लघु भवति कथं गुरु भवति ज्योतिषं ज्योतिंषि अधिकृत्य ज्योतिंषि नाम पिण्डानि आकाशपिण्डानि वा एवं अर्थः वर्तते ज्योतिंषि अधिकृत्य कृतं शास्त्रमिति ज्योतिषं वेदा हि यज्ञार्थमभिप्रवृत्ताः कालानुपूर्वा विहिताश्च यज्ञाः तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेद स वेद यज्ञान् जो ज्योतिषं यः ज्योतिषं जानाति सः यज्ञान् जानाति इति उक्तम् अस्ति ज्योतिषस्य प्रवर्तकाः 18 महर्षयः बभूवुः सूर्यः पितामहो व्यासो वसिष्ठोत्रिः पराशरः अस्माकं दीपकुमार महोदयेनापि पूर्वतनव्याख्याने एतत् सर्वम् उक्तमासीत् अतः शीघ्रगत्या वयं चलामः सूर्यः पितामहो व्यासो वसिष्ठोत्रिः पराशरः कश्यपो नारदो गर्गो मारीचिर्मनुरङ्गिराः लोमशः पुलिशश्चैव च्यवनो यवनो भृगुः शौनको 18 ज्योतिषशास्त्रप्रवर्तकाः एवं प्रणम्य शिरसा कालम् अभिवाद्य सरस्वतीं कालज्ञानं प्रवक्ष्यामि लगधस्य महात्मनः इत्यपि वर्तते अतः एतस्मात् प्रमाणात् वयं वक्तुं शक्नुमः वेदाङ्गज्योतिषशास्त्रस्य प्रवर्तकः कः आसीत् लगधाचार्यः लगधः ज्योतिषं स्कन्धत्रयात्मकं वर्तते त्रयः स्कन्धाः विद्यन्ते सिद्धान्तस्कन्धः संहिता होरा सिद्धान्तसंहिता होरा त्रयः स्कन्धाः वर्तन्ते सिद्धान्तस्कन्धे गणितादिकं भवति गणितादिककार्यं भवति गणनादि इत्यादिकं कार्यं भवति होरायां तु जातकफलादेशादिकं भवति
संहितायां तु द्वयोः अतिरिक्तं सर्वमपि यथा वृष्ट्यादिनिर्णयः भूकम्प अकालादिनिर्णयः यत्र भवति सः स्कन्धः संहितास्कन्धः। आर्यभट्टवराहमिहिर ब्रह्मगुप्त भास्कराचार्य आदयः प्रमुखाः आचार्याः ज्योतिषशास्त्रस्य वर्तन्ते। अन्येपि आचार्याः विद्यन्ते परन्तु प्रमुखाः एते सन्ति। अथ लौकिक संस्कृत वाङ्मयम् इति समापयामः। लौकिक संस्कृत वाङ्मयं चतुर्षु भागेषु विभक्तं वर्तते। इतिहासः, पुराणं, काव्यं, शास्त्रम्। मम ध्वनिः श्रूयते वा? आगम्यतां श्रूयते जी जी जी, सम्यक् सम्यक्। इतिहासः, पुराणं, काव्यं, शास्त्रम्। इतिहास भागे कयोः गणना भवति? रामायण महाभारत ग्रन्थयोः गणना इतिहास भागे वर्तते। लौकिक साहित्ये यः एकः विभागः कृतः इतिहासविभागः, तत्र द्वयोः ग्रन्थयोः गणना भवति, रामायणस्य महाभारतस्य च। एतद् वचनं पुरस्कृत्य एव वाल्मीकिना पुनः व्यास महर्षिणा अथवा कृष्णद्वैपायन मुनिना वेदस्य एव कार्यं कृतमस्ति। वेदस्य विस्तारः करणीयः इति वचनम् अत्र उपलब्धं वर्तते। इतिहासपुराणाभ्यां वेदं समुपबृंहयेत् इति वचनात् रामायणं महाभारतं च इति ग्रन्थद्वयं रचितमस्ति। पुराणं, पुरानवम् इति पुराणम्, अर्थात् प्राचीनं सद् अपि नवीनं यद् भवति तद् भवति पुराणं। पुरानवम् इति पुराणम् इति व्युत्पत्तिः। पुराणेषु प्राचीनभारतस्य इतिहासः निहितः वर्तते। पुराणस्य पञ्चलक्षणं वर्तते। अयं श्लोकः भवद्भिः स्मर्यते एव। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चेति पुराणं पञ्चलक्षणम्। पुराणस्यापि द्विधा विभाजनं क्रियते, महापुराणानि उपपुराणानि। 18 महापुराणानि प्रथितानि सन्ति। ब्रह्मं पाद्मं वैष्णवं च शैवं लैङ्गं च गारुडं नारदीयं भागवतम् आग्नेयं स्कन्दमेव च भविष्यं ब्रह्मवैवर्तं मार्कण्डेयं च वामनं मात्स्यं कौर्मं च वाराहं तथा ब्रह्माण्डसंहितम्। 18 पुराणानि व्यासोक्तानि विदुर्बुधाः। एवमस्ति श्लोकः। उपपुराणानां नामानि झटिति पठामि। सनत्कुमारपुराणम् उपपुराणमस्ति। नारसिंहपुराणं, स्कन्दपुराणं, शिवधर्मपुराणम्, आश्चर्यपुराणं, वारुणपुराणं, कालिकापुराणं, माहेश्वरपुराणं, साम्बपुराणं, सौरपुराणं, पराशरपुराणं, कपिलपुराणं, नन्दिपुराणं, नीलमातापुराणम्। एवमस्ति। काव्यं, कवेः कर्म काव्यम् इति एकं लक्षणमस्ति। वाक्यं रसात्मकं काव्यम् इति द्वितीयं लक्षणम् अथवा द्वितीया परिभाषा वर्तते। विश्वनाथस्य अस्ति एषा परिभाषा। वाक्यं रसात्मकं काव्यं। काव्यं द्विविधं, श्रव्यं दृश्यं। दृश्यश्रव्यभेदात् द्विविधं काव्यं भवति। श्रव्यकाव्ये महाकाव्यं, खण्डकाव्यं, कथा, आख्यायिका अथवा चक्षुरिन्द्रियगोचरं यद् न भवति तत् श्रव्यकाव्यं भवति, अथवा श्रवणेन्द्रियगोचरं यत् काव्यं तत् श्रव्यकाव्यम्। श्रोतुं यत् शक्नुमः। दृश्यं तु रूपकं भवति। रूपकस्य 10 प्रकाराणि भवन्ति। नाटकादि, नाटकमथ प्रकरणं, भाणव्यायोगसंवकारडिमाः, इहा मृगाङ्कविद्यः, एवं रूपकाणि 10। पुनः गद्यपद्यादिभेदेन त्रिविधं भवति काव्यं। गद्यं, पद्यं, चम्पू। चम्पू मध्ये गद्यपद्ययोः मिश्रणं भवति इति चम्पूकाव्यं भवति। एतत् चित्रं किञ्चित् आनन्दाय अवलोकयामः। राजा रविवर्मणा कृतम् एतत् सुन्दरं चित्रमस्ति अभिज्ञानशाकुन्तलस्य। वस्तुतः एतस्य चित्रस्य यद् निर्माणं रविवर्मणा कृतमस्ति तत्र अभिज्ञानशाकुन्तलस्य पठितांशमेव पठित्वा अथवा अंशमेव पठित्वा नाटकं पठित्वैव कल्पनया शकुन्तला कीदृशी आसीत् इति रविवर्मणा कल्पना कृता अस्ति। इत्थम् एतत् चित्रं निर्मितमस्ति। अस्मिन् चित्रे प्रथमाङ्कस्य एव श्लोकस्य वर्णनं वर्तते। यदा दर्भाङ्कुरेण क्षतायाः शकुन्तला व्याजं करोति, बहानानिर्माणं करोति, यत् दर्भाङ्कुरेण मम पादः क्षतिग्रस्तः जातः। वस्तुतः तस्याः प्रयोजनं तु दुष्यन्तदर्शनम् आसीत् इति।
शास्त्रम् इतिहास पुराण पुनः किं किम् आसीत् लौकिक इतिहास पुराण काव्यं शास्त्रं चतुर्थः भागः लौकिक लौकिक वाङ्मयस्य लौकिक संस्कृत वाङ्मयस्य चतुर्थः भेदः अस्ति शास्त्रम्। अमरकोशे ज्ञान विज्ञानयोर्मध्ये कश्चन भेदः अयमपि मुख्यः प्रश्नः भवति कदाचित् परीक्षायां। ज्ञानं किं भवति विज्ञानं किं भवति। मोक्षे धी इति ज्ञानम् अर्थात् मोक्ष विषयकं यदपि अधिगमं कुर्मः तद्भवति ज्ञानं। मोक्ष विषयकम् अर्थं ये ग्रन्थाः पाठयन्ति ते ज्ञानप्रदायकाः ग्रन्थाः उच्यन्ते। विज्ञानम् अन्यत्र शिल्पशास्त्रयोः शिल्प तथा शास्त्रयोः भवति विज्ञानम्। इत्थं वयं विज्ञानस्य अर्थं प्रतिपादयितुं शक्नुमः। विविधं ज्ञानम् अर्थात् शिल्पाणां ज्ञानं शास्त्राणां ज्ञानं भवति विज्ञानं। मोक्षविषयकं ज्ञानं तु अध्यात्मविषयकं विषयकाः ये अंशाः यत्र भवन्ति तद्भवति ज्ञानम् अन्यत् विज्ञानं भवति। अतः शास्त्रं विज्ञानकोटौ आगच्छति शिल्पमपि विज्ञानकोटौ आगच्छति। वास्तुकलाशिल्पम् एवं विविधकलाः विज्ञानांशे आगच्छन्ति। शास्त्रम् अपि विज्ञानं भवति। शास्त्राणि विविधानि सन्ति। दर्शनशास्त्रं साहित्यशास्त्रं धर्मशास्त्रं विज्ञानशास्त्रम् आगमशास्त्रम्। इत्थं दर्शनशास्त्रं दृश्यधातोः करणार्थलिट प्रत्ययेन प्रयोगात् दर्शन शब्दो निष्पद्यते। दृश्यते अनेन इति दर्शनं। दृश्यते अर्थात् अवबुध्यते। दृश्यते इति नेत्राभ्यां दृश्यते इति अर्थः नास्ति, अवबुध्यते इति अर्थः अस्ति। किम् अवबुध्यते वस्तुतत्त्वं वास्तविकस्वरूपं यद् अधिगमं क्रियते तद्भवति दर्शनं। दर्शनं द्विविधं नास्तिकदर्शनम् आस्तिकदर्शनं। नास्तिकदर्शनं किम् ईश्वरं यद् न मनुते तद् न भवति, न तथा नास्ति। किं वेदप्रामाण्यं यत् नाङ्गीकरोति तद्भवति नास्तिकदर्शनं। वेदस्य प्रामाण्यम् अङ्गीकुर्वन्ति आस्तिकदर्शनानि। केवलं वेदप्रामाण्यात् एव आस्तिकदर्शनभेदः वर्तते, न तु ईश्वर आस्थाकारणात्। नास्तिकदर्शनानि त्रीणि वर्तन्ते चार्वाक बौद्ध जैन दर्शनम्। आस्तिकदर्शनानि साङ्ख्य सर्वप्रथमं दर्शनमस्ति साङ्ख्यदर्शनं। पुनः योगदर्शनं साङ्ख्ययोग युगलं वर्तते। दर्शनानां युगलं वर्तते। साङ्ख्ययोगः न्यायवैशेषिकः मीमांसा वेदान्तः पूर्वमीमांसा उत्तरमीमांसा। उत्तरमीमांसायाः एव अपरं नाम अस्ति वेदान्तः। प्रत्यभिज्ञादर्शनम् अस्यैव द्वितीयं नाम अस्ति काश्मीरशैवदर्शनम्। काश्मीरशैवदर्शनस्य नाम अस्ति प्रत्यभिज्ञादर्शनं। JNU परीक्षाया आसीत् अधुना तत्र अयं प्रश्नः कृतः आसीत् प्रत्यभिज्ञादर्शनं कस्य अपरं नाम वर्तते। शुद्धमुत्तरं काश्मीरशैवदर्शनम् अस्ति। साहित्यशास्त्रं साहित्यशास्त्रे आचार्याणां भेदकारणात् भेदाः ये वादाः प्रथिताः वर्तन्ते अर्थात् स्वकीयं मतं प्रतिष्ठापयन्तः ये आचार्याः आसन् तेषां नाम्ना बहवोऽपि वादाः सञ्जाताः। तत्र अलङ्कारप्रस्थानं रसमेव ये अङ्गीकुर्वन्ति ते अलङ्कारप्रस्थाने आगच्छन्ति। भामः जयदेव रुद्रटादयः पुनः भरतः अपि रसमेव अङ्गीकरोति। रीतिप्रस्थानं रीतिरात्मा काव्यस्येति वामनाचार्यः। वक्रोक्तिकाव्यजीवितं कुन्तकः वदति। ध्वनिः आनन्दवर्धनः। औचित्यप्रस्थानं क्षेमेन्द्रस्य अस्ति। रसप्रस्थाने अभिनवगुप्त मम्मट विश्वनाथादयः प्रायेण सर्वेपि अन्ये आचार्याः आलङ्कारिकाः रसप्रस्थाने एव अन्तर्भूताः भवन्ति। धर्मशास्त्रं शास्त्रस्य एव एकम् अङ्गमस्ति। एकं भिन्नमपि शास्त्रं वर्तते धर्मशास्त्रं। धर्मशास्त्रे स्मृतयः आगच्छन्ति। श्रुतिस्तु वेदो विज्ञेयो धर्मशास्त्रं तु वै स्मृतिः। श्रुतिः वेदः धर्मशास्त्रं स्मृतिः भवति। शताधिकाः स्मृतयः उपलभ्यन्ते। प्रमुखाः स्मृतयः इत्थं मनुस्मृतिः याज्ञवल्क्य स्मृतिः अत्रि स्मृतिः विष्णुस्मृतिः
हारीत स्मृतिः, औशनस स्मृतिः, आंगीरस स्मृतिः, यम, आपस्तंभ, संवर्त, कात्यायन, बृहस्पति, पराशर, व्यास, शंख, लिखित, दक्ष, गौतम, शातातप, नारद, वशिष्ठ, प्रजापति स्मृतयः। इत्थं केवलं संकीर्तन मात्रम् अहं कृतवान्। विज्ञानं संस्कृते यद्यद् विज्ञानं वर्तते तद् इह प्रदर्शितमस्ति। गणितं, भौतशास्त्रं, भौतिकशास्त्रं, रसतन्त्रं, भैषज्यम् अर्थात् औषधि विज्ञानं, भैषज्यपदस्य अर्थः औषधि विज्ञानं, संगीतं, संगीतविज्ञानं, वास्तुविद्या विज्ञानान्तर्गते आगच्छति, जीवशास्त्रं, प्राणिशास्त्रं वा, अर्थशास्त्रं, कौटिल्यस्य अर्थशास्त्रं, तत्र राजनीतिशास्त्रं अपि वर्तते, पुनः अर्थनीति अपि वर्तते, विमानशास्त्रं, भरद्वाजस्य विमानशास्त्रं, भूगर्भशास्त्रम् इत्यादि रूपेण विज्ञानकोटौ अपि संस्कृतलौकिकवाङ्मयं विद्यते, अर्थात् संस्कृतलौकिकवाङ्मये विज्ञानस्यापि अंशाः वर्तन्ते। आगमशास्त्रम्, आगम आ अर्थात् समन्तात्, सम्पूर्णरूपेण, आ इत्यस्य अर्थः अस्ति समग्रतया, समन्तात्, चतुर्दिक्, गमयति, प्रापयति इति आगमः। सगुणोपासनस्य निर्गुणोपासनस्य च क्रमं यत् शास्त्रं बोधयति तत् शास्त्रम् आगमः। सगुण ईश्वरस्य भक्तिः कथं करणीया वर्तते, निर्गुण उपासना कथं कर्तव्या वर्तते इति उपासना परकं वर्तते आगमशास्त्रम्। आगमशास्त्रस्य भेदाः शैवागमः, शाक्तागमः, वैष्णवागमः, जैनागमः। शैवागमः यत्र परशिवः एव उपास्य देवता वर्तते, परशिवस्य एव उपासना यत्र क्रियते शैवागमः। शाक्तागमे परशिवस्य या शक्तिः वर्तते, काली, महाकाली अर्थात् देवीनां यत्र भक्तिमार्गः उल्लिखितः वर्तते सः आगमः शाक्तागमः वर्तते। वैष्णवागमः अत्र विष्णुः एव आराध्यदेवः वर्तते, विष्णोः उपासना एव वैष्णवागमे क्रियते। अत्र हिंसादिककार्यकं वैष्णवागमे न भवति, शाक्तागमे शैवागमे तु कदाचित् तान्त्रिकप्रक्रियासु हिंसा, मदिरापान इत्यादिकं भवति, परन्तु वैष्णवागमे न भवति, जैनागमे अपि न भवति। जैनागमे तिस्रः आराध्यदेवताः वर्तन्ते, देवः, गुरुः, शास्त्रं च। देवगुरुशास्त्राणां यत्र आराधना क्रियते तस्य आगमस्य नाम अस्ति जैनागमः।